इयम् आकाशवाणी सम्प्रति वार्ताः श्रूयन्ताम्। प्रवाचको नरेन्द्रदत्तः सेमवालः। आदौ मुख्यवार्ताः। भाजपेति दलस्य कार्यकारी अध्यक्षः नितिन नवीनः नूतन राष्ट्रिय अध्यक्षत्वेन अद्य निर्वाचितः। नवदिल्ल्यां दलस्य कार्यालये प्रधानमन्त्रिणः अन्येषां वरिष्ठनेतॄणाम् उपस्थितौ च अध्यक्षस्य कार्यभारं स्वीकृतवान्। प्रधानमन्त्री अधोरेखितवान् यत् श्रीनवीनस्य पार्श्वे युवशक्तेः संघटनकार्यस्य च विस्तृतः अनुभवः अस्ति, यः दलस्य कार्यकर्तॄणां कृते अतीव लाभप्रदः भविष्यति। प्रवर्तन निदेशालयेन अद्य केरल, तमिलनाडु, कर्णाटक राज्याणाम् 21 स्थानेषु धनशोधन निवारण अधिनियमस्य अन्तर्गतम् अन्वेषणकार्याणि कृतानि। तमिलनाडु राज्यस्य राज्यपालः आर्.एन्. रवि अद्य राज्य विधानसभायां तस्य प्रथागत अभिभाषणस्य भागरूपेण सज्जीकृतं DMK सर्वकारेण लिखितं प्रपत्रम् अशुद्धिकारणात् पठितुम् अस्वीकृतवान्। अपि च लद्दाखस्य लेह नगरे खेलो इंडिया शीतकालीन सत्रीय क्रीडायाः 6ठमं संस्करणं समारभत। अथ वार्ताः विस्तरेण। भाजपेति दलस्य कार्यकारी अध्यक्षः नितिन नवीनः नूतन राष्ट्रिय अध्यक्षत्वेन अद्य निर्वाचितः। दलस्य राष्ट्रिय निर्वाचनाधिकारी डॉ के लक्ष्मण इत्येषः दलाध्यक्षत्वेन श्रीनवीनस्य नियुक्ति घोषणां कृतवान्। नवदिल्ल्यां भाजपा दलस्य मुख्यालये संघटन पर्वणः अवसरे निर्वाचनस्य प्रमाणपत्रं च तस्मै प्रायच्छत्। भाजपा दलस्य वरिष्ठः नेता प्रधानमन्त्री च नरेन्द्र मोदी, केन्द्रीय मन्त्री अमित शाहः, राजनाथ सिंहः, JP नड्डा, नितिन गडकरी च श्रीनवीनस्य सम्मानम् अकुर्वन्। अस्मिन् अवसरे प्रधानमन्त्रिणा नरेन्द्र मोदिना भाजपा दलस्य राष्ट्रिय अध्यक्षत्वेन नियुक्ताय नवीन वर्याय वर्धापनं प्रदत्तम्। सहैव प्रधानमन्त्रिवर्यः भाजपेति दलं विश्वस्य बृहत्तमं दलत्वेन अपि समबोधयत्। प्रधानमन्त्री अधोरेखितवान् यत् श्रीनवीनस्य पार्श्वे युवशक्तेः संघटनकार्यस्य च विस्तृतः अनुभवः अस्ति, यः दलस्य कार्यकर्तॄणां कृते अतीव लाभप्रदः भविष्यति। नितिन जी खुद भी एक प्रकार से मिलेनियल है। वो उस जनरेशन से है जिसने भारत में बड़े आर्थिक, सामाजिक और टेक्नोलॉजिकल परिवर्तन होते देखे हैं। वो उस जनरेशन से है जिसने बचपन में रेडियो से सूचनाएं पाई और आज AI के भी एक्टिव यूजर है। प्रधानमन्त्री नरेन्द्र मोदी इत्यपि अकथयत् यत् विगतेभ्यः मासेभ्यः संघटनस्य लघुत्तमात् विभागात् आरभ्य राष्ट्रिय अध्यक्षस्य निर्वाचनपर्यन्तं च सम्पूर्ण प्रक्रिया पूर्णतया लोकतान्त्रिक रूपेण कृता अस्ति। बीजेपी एक संस्कार है, बीजेपी एक परिवार है। हमारे यहाँ मेंबरशिप से भी ज्यादा रिलेशनशिप होती है। बीजेपी एक ऐसी परंपरा है जो पद से नहीं प्रक्रिया से चलती। हमारे यहाँ पदभार एक व्यवस्था है और कार्यभार ये जीवन भर की जिम्मेदारी है। हमारे यहाँ अध्यक्ष बदलते हैं लेकिन आदर्श नहीं बदलते। सभां सम्बोधयन् नवनिर्वाचितः भाजपा दलस्य राष्ट्रियः अध्यक्षः नितिन नवीनः दलस्य सर्वोच्च स्थानं प्राप्तुं प्रधानमन्त्रिणं प्रति कृतज्ञतां प्रकटितवान्। आज माननीय प्रधानमंत्री जी उसको आत्मसात करते हुए विकसित भारत की परिकल्पना हम सबके सामने रखी है और आज 140 करोड़ भारतवासी अपने आप को इस विकसित भारत के सपने के साथ जोड़कर देश को आगे बढ़ाने में लगा है। मैं इसके लिए तहे दिल से माननीय प्रधानमंत्री जी का आभार व्यक्त करता हूँ। श्री नवीनः भाजपा दलस्य इतिहासे कनिष्ठतमः राष्ट्रिय अध्यक्षः अस्ति। सहैव बिहारतः प्रथमः भाजपा नेता अस्ति, यः अस्मिन् पदे नियुक्तः अस्ति। सः सम्प्रति पटना मण्डलस्य बांकीपुर विधानसभा क्षेत्रस्य प्रतिनिधित्वं करोति। सहैव नीतीश कुमारस्य नेतृत्वे बिहार सर्वकारे मार्ग निर्माण विभागमपि धारयति। प्रवर्तन निदेशालयेन अद्य केरल, तमिलनाडु, कर्णाटक राज्याणाम् 21 स्थानेषु धनशोधन निवारण अधिनियमस्य अन्तर्गतम् अन्वेषणकार्याणि कृतानि। शबरीमाला मन्दिर सम्बद्धस्य स्वर्णस्य अन्य मन्दिर सम्पत्तीनां च दुर्विनियोगस्य विषये एतानि अन्वेषणानि कृतानि।
अन्वेषणस्य अनन्तरं केरल अपराधशाखया पञ्जीकृताः अनेकाः प्राथमिक्यः सन्ति, यासु त्रावणकोर देवस्वं बोर्ड इत्यस्य अधिकारिभिः, स्वायत्तव्यक्तिभिः, मध्यस्थैः, आभूषणविक्रेतृभिः च सम्बद्धानि गहनपराधिक षड्यन्त्राणि प्रकाश्यन्ते। प्रारम्भिक अन्वेषणस्य अनुसारं स्वर्ण परिहित पवित्र कलाकृतयः आधिकारिक अभिलेखेषु ताम्रफलकरूपेण प्रस्तुताः आसन्, तथा च 19-द्विसहस्रतमाब्दात् आरभ्य 25-2000 कालखण्डे मन्दिर परिसरात् अवैधरूपेण निष्कासिताः। चेन्नई कर्णाटकनगरयोः निजसौकर्येषु रासायनिक प्रक्रियामाध्यमेन एतत् स्वर्णं निष्कासितम् इति कथ्यते। अन्वेषणे सबरीमाला नगरे अन्यानां वित्तीय अनियमिततानां संकेताः अपि प्राप्ताः, यासु मन्दिरनैवेद्यानाम् अनुष्ठानानां च दुर्विनियोगः अपि अन्तर्भवति। संस्कृतवार्तायाः संस्करणम् इदानीम् आकाशवाणीतः प्रसार्यते। सममेव अयं कार्यक्रमः आकाशवाण्याः अन्तर्जालपटले www.newsonair.gov.in इत्यत्र अथ न्यूज ऑन एआईआर इति चलदूरभाषीय तन्त्रांशे अपि उपलब्धो भविष्यति। तमिलनाडु राज्यस्य राज्यपालः आर.एन. रविः अद्य राज्यविधानसभायां तस्य प्रथागत अभिभाषणस्य भागरूपेण सज्जीकृतं डीएमके सर्वकारेण लिखितं प्रपत्रम् अशुद्धिकारणात् पठितुम् अस्वीकृतवान्। लोकभवनं विस्तृतं स्पष्टीकरणं प्रायच्छत् यत् तस्य माइक्रोफोन इत्यस्य पुनः पुनः पिधानेन तथा च सभायाः पुरतः स्वमतं स्थापयितुम् अनुमतिं न प्राप्तुं राज्यपालः भाषणं पठितुम् अस्वीकृतवान्। लोकभवनम् अकथयत् यत् तमिलनाडु सर्वकारस्य तन्मतं यस्मिन् राज्येण 12 लक्षकोटिरूप्यकाणां निवेशः आकर्षितः अस्ति इति सत्यात् बहुदूरमस्ति। तमिलनाडु राज्यस्य मुख्यमन्त्री एम.के. स्टालिन इत्येषः अवदत् यत् राज्यपालस्य ईदृशं कार्याचरणं निर्वाचित सर्वकारस्य अपमानम् अस्ति। सहैव तेन एतत् कार्यम् असंवैधानिकम् इति प्रोदीरितम्। पंजाब आरक्षिबलैः अद्य ऑपरेशन प्रहार इत्यभियानस्य आरम्भः कृतः। राज्यम् अपराधमुक्तं कर्तुम् अपराधिनः च निगडितुम् अद्यारभ्य सम्पूर्णे पंजाब राज्ये 12,000 आरक्षकाधिकारिणां 2,000 दलानि अन्वेषणाभियानं प्राचालयन्। चण्डीगढ़ नगरे पत्रकार सम्मेलने पंजाब राज्यस्य आरक्षक महानिदेशकः गौरव यादवः अवदत् यत् आरक्षकाः 60 संख्याकानां प्रमुखापराधिनां तेषां 1200 सहयोगिनां च अन्वेषणं कुर्वन्तः सन्ति, ये अपराधेषु संलग्नाः वर्तन्ते। सः अवदत् यत् तेषां सर्वेषां विरुद्धं कठोरं कार्याचरणं विधास्यते। सः अवदत् यत् तेभ्यः साहाय्य प्रदायिकाः वित्तपोषणं, सुरक्षिताश्रयाः, शस्त्र आपूर्ति श्रृंखलाः, सम्प्रेषण श्रृंखला चेत्यादिभिः सम्बद्धाः सम्पूर्ण व्यवस्थाः भग्नाः भविष्यन्ति। अपराध विरुद्ध सहायिकां 9394693946 इति दूरभाष संख्याम् उद्घाट्य सः नागरिकान् पंजाब राज्यं सुरक्षित राज्यं कर्तुं स्वक्षेत्रेषु अपराध गतिविधीनां विषये सूचयितुं समाहूतवान्। उपराष्ट्रपतिः सीपी राधाकृष्णन् वर्यः अद्य महादेव देसाई पुस्तकालय विस्तारः इत्यस्य उद्घाटनम् अकरोत्। सहैव नवदिल्ल्याम् एज ऑफ एनलाइनमेंट महात्मा गांधीज विजन इत्येतस्य पुस्तकस्य विमोचनमपि सः अकरोत्। उपराष्ट्रपतिः नवदिल्ल्यां गांधी आश्रम इत्यत्र हरिजन सेवक संघः इत्यस्य यात्रां कुर्वन् एतस्य पुस्तकस्य विमोचनं कृतवान्। श्री राधाकृष्णन् वर्यः आश्रमस्थस्य कस्तूरबा संग्रहालयस्य अपि यात्राम् अकरोत्। एकस्मिन् सामाजिक सन्देशमाध्यमे श्री राधाकृष्णन् वर्यः अकथयत् यत् पुस्तकालयाः सामाजिक परिवर्तनस्य साधनानि सन्ति। सः अकथयत् यत् ज्ञानेन चरित्रं, विवेकः, सामाजिक दायित्वं च आकृतिं लभन्ते। प्रधानमन्त्री नरेन्द्र मोदी अद्य भारतस्य वस्त्रक्षेत्रस्य उदयं प्रकाशितवान्। केन्द्रीयमन्त्रिणा गिरिराजसिंहेन राष्ट्रियदैनिकाय लिखितम् एकं सामाजिक सन्देशपटले प्रकाशयन् श्री मोदी अकथयत् यत् वस्त्रक्षेत्रं पारम्परिकोद्योगात् संवर्ध्य आजीविका सृजनस्य जनकेन्द्रित विकासस्य च स्वरूपे परिवर्तयितुं लेखे लिखितमस्ति। लद्दाखस्य लेह नगरे खेलो इंडिया शीतकालीन सत्रीय क्रीडायाः 6ठमं संस्करणं समारभत। उपराज्यपालः कविन्दर गुप्ता इत्येषः कार्यक्रमस्य उद्घाटनम् अकरोत्। 21 राज्याणां केन्द्रशासित प्रदेशानां च क्रीडकाः अस्मिन् स्पर्धायां भागं स्वीकरिष्यन्ति। इति वार्ताः।